श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं कामेश्वरप्राणनाढ्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 2 अध्यायं 1 मत्स्यगन्धि उत्पत्ति। ओं नमः चण्डिकायै ऋषयौ वोचुः आश्चर्यकरमेतत्ते वचनं गर्भहेतुकं सन्देहोऽत्र समुत्पन्नः सर्वेषां नस्तपस्विन्यां माता व्यासस्य मेधाविन् नाम्ना सत्यवतीति च विवाहिता पुरा ज्ञाता राज्ञा शन्तनुना यता तस्याः पुत्रः कथं व्यासः सती स्वभवने स्थिता ईदृशी सा कथं राज्ञा पुनः शन्तनुनावृता तस्यां पुत्रावुभौ जातौ तत्त्वं कथय सुव्रत विस्तरेण महाभाग कथं परमपावनीम् उत्पत्तिं वद व्यासस्य सत्यवत्यास्तथा पुनः श्रोतुकामः पुनः सर्वे ऋषयः संशितव्रताः सूत उवाच प्रणम्य परमां शक्तिं चतुर्वर्गप्रदायिनीम् आदिशक्तिं वदिष्यामि कथां पौराणिकीं शुभां यस्योच्चारणमात्रेण सिद्धिर्भवति शाश्वती व्याजेनापि हि बीजस्य वाग्भवस्य विशेषतः सम्यक् सर्वात्मना सर्वैः सर्वकामार्थसिद्धये स्मर्तव्या सर्वथा देवी वाञ्छितार्थप्रदायिनी राजोपरिचरो नाम धार्मिकः सत्यसङ्गरः चेति देशपति श्रीमान् तेनारूढस्तु सर्वत्र याति दिव्येन भूपतिः न भूमा उपरिस्तोऽसौ तेनोपरिचरो वसुः विख्यातः सर्वलोकेषु धर्मनित्यस भूपतिः तस्य भार्या वरारोह गिरिका नाम सुन्दरी पुत्राश्चास्य महावीर्याः पञ्चासन्नमितौ च सः पृथक् देशेषु राजानः स्थापितास्तेन भूभुजा वसोस्तु पत्नी गिरिका कामान् काले निवेदयन् ऋतुकालमनुप्राप्ता स्नाता पुंसवने शुचिः तदः पितरश्चैनम् ऊचुर्जहि मृगानिति वने स्थितः स राजर्षिः चित्ते सस्मारभामिनीम् अतीव रूपसम्पन्नां साक्षात् श्रियमिवापरां तस्य रेतप्रचस्कन्द स्मरतस्तां च कामिनीं वटपत्रे तु तद्राजा स्कन्नमात्रं समाक्षित्पत् इदं वृथा परिस्कन्नं रेतो वै न भवेत् कथं ऋतुकालं च विज्ञाय मतिं चक्रे नृपस्तदा अमोघं सर्वथा वीर्यं मम चैतन्य संशयः प्रियायै प्रेषयाम्येतद् इति बुद्धिमकल्पयत् शुक्रप्रस्थापने कालं महिष्या प्रसमीक्ष्य मत्प्रियार्थम् इदं सौम्य गृहीत्वा त्वं गृहं नय गिरिकायै प्रयच्छाशु तस्यात्वार्तवमद्य वै सूतोवाच इत्युक्त्वा प्रददौ पर्णं शेनाय नृपसत्तमः स गृहीत्वोत्पपाताशु गगनं गतिवित्तमः गच्छन्तं गगनं शेनं धृत्वा चञ्चुपुटे पुटं तपपश्यत् तथा छायान्तं खगं शेनस्तथा परः आमिषं स तु विज्ञाय शीघ्रमभ्यध्रुवत् खगं तुण्डयुध्य मताकाशे तावुभौ सम्प्रचक्रतुः युध्यतोरपतध्रेतः तच्चापि यमुनाभसि
कुर्वन्ती जलकेलिं सा जले मग्ना चचार सा जग्राहचरणं नारी द्विजस्य वरवर्णिनी प्राणायामपरसोऽथो दृष्ट्वा तां कामचारिणीं शशाप भवमत्सी त्वं ध्यानविघ्नकरी यतः सा शप्ता विप्रमुख्येन बभूव यमुनाचरी शपरी रूपसम्पन्ना यद्रिका च वराप्सराः शेनपाद परिपृष्टं तच्चुक्रं मतवासवी जग्राह तरसाप्येत्य साद्रिका मत्स्यरूपिणी अतः कालेन कियता मत्स्यीं तां मत्स्यजीवनः सम्प्राप्ते दशमे मासि बालकुमारसुभगः तथा कन्या शुभानना दृष्ट्वाश्चर्यमिदं सोऽथ विस्मयं परमं गतः राज्ञे निवेदयामास पुत्रौ द्वौ तु जशोद्भवौ राजापि विस्मयाविष्टः सुतं जग्राह तं शुभं स मत्स्यो नाम राजासो धार्मिकः सत्यसङ्गरः वसुपुत्रो महातेजाः पित्रा तुल्यपराक्रमः कालिका वसुना दत्ता तरसा जलजीविने नाम्ना कालीति विख्याता तथा मत्स्योदरी च मत्स्यगन्धेति नाम्ना वै गुणेन समजायत विवर्धमाना दाशस्य गृहे सा वासवी शुभा ऋषयो ऊचुः अद्रिका मुनिना किं बभुव पुनस्तस्याप्सराया वदस्व तत् शापस्यान्तं कथं सूत कथं स्वर्गमवापसा सूत उवाच शप्ता यदा सा मुनिना विस्मिता सम्बभूवः स्तुतिं चकार विप्रस्य दीनेव रुदती तथा तयावान् ब्राह्मणप्राह तां तदा रुदतीं स्त्रियं मा शोकं कुरु कल्याणी शापान्तं ते वदाम्यहं मत्क्रोधशापयोगेन मत्स्ययोनिं गता शुभे मानुषौ जनयित्वा त्वं शापमोक्षमवाप्स्यसि इत्युक्ता तेन सा प्राप मत्स्यदेहं नदीजले बालको जनयित्वा सा मृता मुक्ता च शापतः सन्त्य एवं जाता वरा पुत्री मत्स्यगन्धा वरानना पुत्रीव पाल्यमाना सा दाशगेहे व्यवर्धत मत्स्यगन्धा तदा जाता किशोरी चाति सुप्रभा तस्य कार्याणि कुर्वाणा वासवी चाति सुप्रभा इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां द्वितीयस्कन्धे मत्स्यगन्धोत्पत्तिवर्णनं नाम प्रथमोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।